नित्यानन्द गुरुवे मङ्गलम्। ॐ नमः श्री नित्यानन्द गुरुवे मङ्गलम्। गुरुदेव मङ्गलम् गुरुदेव मङ्गलम्। गुरु ब्रह्मा गुरु विष्णु गुरु शिवने मङ्गलम्। गुरु ब्रह्मा गुरु विष्णु गुरु शिवने मङ्गलम्। श्री नित्यानन्द गुरुवे मङ्गलम्। आत्ममङ्गलम् शिवात्ममङ्गलम्। आत्ममङ्गलम् शिवात्ममङ्गलम्। परमात्मा मङ्गलम् विमलात्मा मङ्गलम्। ब्रह्ममङ्गलम् परब्रह्ममङ्गलम्। ब्रह्ममङ्गलम् परब्रह्ममङ्गलम्। ब्रह्मा विष्णु महेश्वर सर्वमङ्गलम्। ब्रह्मा विष्णु महेश्वर सर्वं मङ्गलम्।